मंगलेन प्रारंभामहे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात्। कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं च सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमस्कारः पुनश्च। कथं सन्ति सर्वे? नमस्ते महोदय। नमस्ते। नमस्ते महोदय। का वार्ता? गमनागमनं निरोधः इदानीमपि अस्ति बेंगळूरुनगरे। एवं वा? गमनागमनरोध अधुना नास्ति खलु? अस्ति अस्ति अस्ति, अधुनापि अस्ति। अपि अस्ति। 14 दिनाङ्के पर्यन्तम् अस्ति। 14 दिनाङ्के। एवम्। अधुना स्थितिः तु सामान्या एव वा? आम्, स्थितिः बहु सामान्यं। अन्यत्र? अस्तु, तर्हि आरम्भं कुर्मः। तर्हि यावत्पर्यन्तं किञ्चित् यत् यत् पठितं तस्य पुनस्मारणं कुर्मः। कर्तरी प्रयोगे तवतु प्रत्यय पठितवन्तः। तवतु प्रत्यय अनन्तरं कर्तरी प्रयोगे लट् लकार तु वयं सर्वे जानीमः। लट् लकार लङ् लकार लुट् लकार लोट् लकार। अनन्तरम् अस्मिन् पाठ्यक्रमे लिङ् लकार अपि पठितवन्तः। लिङ् लकार विधिलिङ् लकार पठितवन्तः। तस्य प्रयोजनं कदा भवति? लिङ् लकारस्य कोऽपि वक्तुं शक्नोति वा? लिङ् लकारस्य प्रयोजनं कदा? यदि संभावना अस्ति चेत् मुख्यतः संभावना अस्ति चेत् तस्य उपयोगं भवति। तस्य रूपाणि कथं भवति? यदा भू धातु स्वीकरोतु। भवेत् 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 भवेतां भवेयुः तथैव। अनन्तरं कर्मणि प्रयोगे अपि लट् लकार पठितवन्तः खलु? कर्मणि प्रयोगे लट् लकार। क्रियते, पीयते, दीयते, पठ्यते, पाठ्यते, स्थीयते, एतानि सर्वाणि कर्मणि लट् लकारस्य रूपाणि सन्ति। कर्मणि वा भावे। यथा अकर्मक धातु अस्ति चेत् भावे प्रयोगः भवति। तिष्ठति, स्थीयते, हस्यते, रुद्यते। अनन्तरं कर्मणि मध्ये किं पठितवन्तः? कर्मणि लिङ् अपि पठितवन्तः वा? लङ् अपि पठितवन्तः वा? लङ् लकार कर्मणि तेषां रूपाणि कथं सन्ति? लोट् अपि अपठ्यत् अपठ्यत क्षम्यताम् अपठ्यत पठ्यताम् अपठ्यताम् अपठ्यन्त तथैव भवति। अनन्तरं कर्मणि मध्ये तव्यत् अन्यर् क्षम्यताम् लोट् अपि कर्मणि लोट् अपि पठितवन्तः। कर्मणि लोट् तेषां रूपाणि कथं सन्ति? पठ्यतां पठ्येतां पठ्यन्तां। कृपया उच्यतां। कृपया संस्कृतवाक्यम् उच्यतां। कृपया संस्कृतवाक्यानि उच्यन्ताम् इति भवति। कर्मणि लोट्। अनन्तरं कर्मणि मध्ये प्रत्ययान्तं किं पठितवन्तः वयं? यथा तव्यत् अन्यर् पठितवन्तः। तव्यत् अन्यर् इति पठितवन्तः। तेषां रूपाणि कथं सन्ति? स्वप्ना महोदय। पठितव्यं पठनीयं। पठितव्यं पठनीयं। एकं वाक्यं करोतु पठितव्यं पठनीयम् उपयुज्य। अस्माभिः व्याकरणं पठनीयम्। अस्माभिः व्याकरणं पठनीयं। पठितव्यं पठितव्यम्। उत्तमम्। अन्य केचन रूपाणि वदन्तु।
तव्यतनियर् मध्ये यथा किं वदामः, पिब पिब पा धातु स्वीकरोतु, तस्य तव्यतनियर् रूपं कथमस्ति? पातव्यं पातव्यं पीबनीयं पानीयं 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 पातव्यं, हाँ पातव्यं तु अस्ति। अनन्तरं वद् धातु अस्ति, वदति, तर्हि किं भवति? अनिल महोदय। वदनीयं वदितव्यं वदनीयं वदितव्यं वदितव्यं वक्तव्यं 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 करोतु, एकं वाक्यं करोतु। वक्तव्यं मया सत्यं मया सत्यं वक्तव्यं, मया सत्यं मया सत्यवचनानि सत्यवचनं वक्तव्यं, सत्यवचनं वक्तव्यं, मया सत्यवचनानि वक्तव्यानि वक्तव्यानि, मया सत्यवचनानि वक्तव्यानि, मया संस्कृतगीतानि मया संस्कृतगीतानि वक्तव्यानि, वदनीयानि वक्तव्यानि, मया संस्कृतगीतं मया संस्कृतगीतं वदनीयं और वक्तव्यं वक्तव्यं, अस्माभिः संस्कृतश्लोकः अस्माभिः संस्कृतश्लोकः वक्तव्यः वदनीयः वक्तव्यः वदनीयः अस्तु। तर्हि यावत्पर्यन्तम् एतावत्पर्यन्तं वयं सर्वे पठितवन्तः। अत्र अस्ति वा कोऽपि प्रश्नः वा शङ्का कुत्रापि? महोदय, गतकक्षाये डॉक्युमेंट मध्ये लोट लट् नास्ति, लोटी लटी अस्ति। लोटी लटी लट् इति शब्दं स्वीकरोतु, तस्य सप्तम्यान्तं वचनं किं भवति? लट् लटौ लटः, लटं लटौ लटः, लटा, तादृश। लटी लटी सप्तमी, लटी। आम् आम् महोदय। लोटी लटी तथैव भवति। धन्यवादः। अस्तु, तर्हि अद्य वयं कानिचन सुभाषितानि नाम सुभाषितानां पठनं कुर्मः। अस्माकं पाठ्यक्रमे सुभाषितानि अपि सन्ति। सुभाषितानि नाम एतस्मात् पूर्वं कृतवन्तः वा वयं केचन कानिचन सुभाषितानि? आं महोदय। तर्हि अद्यापि किञ्चित् स्वीकुर्मः। एकनिमेषम्, अत्र किञ्चित् हैङ्ग् भवति। अत्र कापि समस्या, काचित् समस्या अस्ति। अस्तु, तर्हि तस्मात् पूर्वं वयं चित्चन् प्रयोगः अपि पठितवन्तः खलु? चित्चन् प्रयोग क्षम्यताम्, एकनिमेषं, पुनः एकवारम्। दृश्यते वा अधुना? आं महोदय। कस्य क्रमः अस्ति? प्रथमः स्वप्ना महोदया भवती पठतु। प्रथमं पङ्क्तिं पठतु। लभेत सिकतासु तैलमपि यत्नतः पीडयन्। लभेत सिकतासु
तैलमपि यत्नतः पीडयन्। सरस्वती महोदय द्वितीयं पंक्तिं पठतु। पिबेच्च मृगतृष्णिकासु सलीलं पिपासार्दितः। तृतीयः इन्दिरा नास्ति, चतुर्थः अग्रे कस्य क्रमः अस्ति पठन्तु। कदाचिदपि पर्यटन् शशविषाणमासादयेत्। न तु रोगाश्च शत्रव इव प्रहरन्ति देहम्। न एतावदेव पठन्तु। एतत् प्रथमम् अस्ति सुभाषितं। मम ध्वनिः आयाति वा? तत्र मध्ये खण्डितः अभवत्। पुनः एकवारं। तर्हि एतदेव स्वीकुर्मः। प्रथमं सुभाषितम् अस्ति लभेत् सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणामासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तम् आराधयेत्। अधुना अत्र पश्यामः तस्य पदविभागं कुर्मः। अत्र प्रथमं पदं किमस्ति? लभेत। लभेत आत्मनेपदी धातु अस्ति खलु? लभ। कस्मिन् लकारे अस्ति लभेत? लिङ् लकारे अस्ति। उत्तमं। विधिलिङ् लकारे अस्ति लभेत। लभेत। सिकतासु सरलमस्ति। सिकतासु सिकता इत्युक्ते मृत्तिका अस्ति खलु? अस्माकं आङ्ग्लभाषायां सैंड इति उच्यते। सिकतासु कस्मिन् विभक्तौ अस्ति? कस्यां विभक्तौ अस्ति? क्षम्यतां। सिकतासु सप्तमी मध्ये अस्ति। बहुवचनं। लभेत् सिकतासु तैलं। तैलं तु जानीमः वयं सर्वे। तैलम् अपि यत्नतः इत्युक्ते यत्न करोति, प्रयत्नं करोति। यत्नतः प्रयत्नेन, प्रयत्नात्, यत्नतः पंचमी अस्ति अत्र। यत्नतः पीडयन्। पीडयन् इत्युक्ते पीडयन् इत्युक्ते महता कष्टेन। तत्र अत्र महता यत्नेन यदा सिकतासु अपि तैलम् अपि लभेत। तैलम् अपि लभेत। कुतः लभेत तैलं? यत्नतः लभेत। कुत्र लभेत तैलं? सिकतासु। लभेत सिकतासु तैलमपि यत्नतः पीडयन्। वस्तुतः तत् शक्यम् अस्ति वा? सिकतासु तैलं वयं प्राप्तुं शक्नुमः वा? न। परञ्च सुभाषितकारः किं वदति? लभेत सिकतासु तैलमपि यत्नतः। नाम सिकतासु अपि तैलं वयं प्राप्तुं शक्नुमः इति तस्य आशयः। अग्रे महोदय, सिकतासु अर्थं? सिकतासु इत्युक्ते यथा आङ्ग्लभाषायाम् उच्यते खलु सैंड इति। लभेत् सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च। पठतु। अत्र किमस्ति? पिबेच्च।
पिबेत् पिबेत् पुनः कस्मिन् लकारे अस्ति? इति विधिलिङ्ग्। पिबेत् च मृगतृष्णिकासु मृगतृष्णिकासु मृगतृष्णि मृगतृष्णिकासु मृगतृष्णिका मृगतृष्णिका इत्युक्ते किम्? यथा मिराज कुत्र कुत्र वर्तते मृगतृष्णिका? डेजर्ट मरुभूम्याम् अस्ति खलु। तत्र भासः नाम तत्र तस्य जलम् अस्ति इति भासते, परन्तु तत्र जलं न भवति। जलं नास्ति परन्तु जलम् अस्ति इति भासते। तेन कारणेन उष्ट्र वा अन्ये जन्तवः ते धावन्ति तं प्रति धावन्ति, परञ्च तत्र जलं न लभते। परञ्च अत्र सुभाषितकारः किं वदति? पिबेच्च मृगतृष्णिकासु सलिलम्। सलिलम् इत्युक्ते जलं जलं सलिलम् सलिलम्। सः किं वदति? पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः पिपासार्दितः पिपासेन ग्रस्तः पिपासया ग्रस्तितः पिपासया नाम यः पिपासितः अस्ति पिपासा सलिलम् इत्युक्ते किम्? सलिलम् इत्युक्ते जलं जलं। तर्हि प्रथमं किम् अस्ति? सिकतासु महोदय पिपासात् आर्दितः भवति। पिपासात् आर्दितः पिपासार्दितः पिपासार्दितः वस्तुतः पिपासायाः आर्दितः। सम्यक् एव। पिपासात् नाम पिपासायाः पिपासार्दितः। पिपासार्दितः नाम अत्र समासः अस्ति। नाम यस्मिन् पिपासा अस्ति सः पिपासार्दितः। यस्मिन् पिपासा अस्ति सः पिपासार्दितः। पिपासायाः आर्दितः किल? नाम पिपासया आर्दितः नाम यस्मिन् तत्र भावः अस्ति। पिपासा इति भावः अस्ति, नाम सा स्थितिः अस्ति, सः पिपासार्दितः। तर्हि प्रथम्यां पंक्तौ किं वदति? लभेत् सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः पिपासार्दितः। कदाचिद् अपि अत्र किमस्ति? कदाचित् अस्ति। कदाचित् अपि पर्यटन कदाचिदपि पर्यटन। पर्यटन इत्युक्ते यः पर्यटनं करोति, नाम यः अधुना अत्र शत्रुप्रत्ययः अस्ति पर्यटन। कदाचिद् अपि पर्यटन अधुना क्रिया प्रचलति, नाम सर्वत्र अटनस्य क्रिया प्रचलति। कदाचिद् अपि पर्यटन शशविषाणं आसादयेत् आसादयेत्। पुनः आसादयेत् कस्मिन् लकारे अस्ति? लिंग लकारे अस्ति खलु। लिंग लकारे अस्ति। कदाचिदपि पर्यटन शशविषाणम् आसादयेत्। शशविषाणम् इत्युक्ते शश इत्युक्ते किम्? रैबिट।
तत्र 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 विषाणम् अस्ति वा अनिल महोदय? विषाणं शशस्य विषाणम् अस्ति वा? विषाणं कोरोना विषाण विषाणं विषाणम् इत्युक्ते हॉर्न्स् आङ्ग्लभाषायां हॉर्न्स् इति उच्यते खलु। अस्ति वा? नास्ति। परञ्च सः किं वदति, कदाचित् अपि पर्यटन् कदाचित् अपि यदा भवान् वा यदा कोऽपि भ्रमति तदा शशविषाणम् आसादयेत्। शशविषाणम् आसादयेत् इत्युक्ते प्राप्नुयात्। कदाचित् अपि पर्यटन् शशविषाणम् आसादयेत् इत्युक्ते पश्यन्तु अत्र नाम अत्र वस्तुतः सर्वत्र अशक्यम् अस्ति। नाम सिकतासु तैलम् अशक्यम् अस्ति, मृगतृष्णिकासु सलिलम् अशक्यम् अस्ति, पर्यटन् शशविषाणम् अशक्यम् अस्ति। अस्ति वा नास्ति? सः वदति एतत् सर्वं शक्यम् अस्ति, प्रायशः एतत् सर्वं शक्यम् अस्ति, परञ्च किं शक्यं नास्ति? निश्चयेन किं शक्यं नास्ति? न तु प्रतिनिविष्ट मूर्खजनचित्तम् आराधयेत्। न तु प्रतिनिविष्ट मूर्खजनम्, अत्र प्रतिनिविष्ट प्रतिनिविष्ट मूर्ख इति एकः शब्दः अस्ति। मूर्खजन चित्तम् आराधयेत्, न तु प्रतिनिविष्ट मूर्खजन चित्तम् आराधयेत्। मूर्खजन चित्तम् एकं पदमेव खलु? एक एव पद, परञ्च अत्र अहं मूर्खजनस्य चित्तम् इति मूर्खजनचित्तम् मूर्खजनस्य चित्तम् इति मूर्खजनचित्तम् इति एक प्रतिनिविष्ट मूर्खजन। प्रतिनिविष्ट मूर्खजन यः बलात् मूर्खता दर्शयति, यः बलात् मूर्खता, यः केचन जनाः सन्ति चेत् कठोराः सन्ति। नाम यत् स्वमतम् अस्ति तत् कदापि न त्यजन्ति। ते मूर्खाः, ते बलात् मूर्खाः सन्ति। ते कदापि किमपि अन्यत् विचारधारां न स्वीकुर्वन्ति। नाम मूल विचारधारा न यत्र कुत्र अस्ति। किञ्चित् यदा किञ्चित् ज्ञानम् अस्ति चेत् तथापि ते वदन्ति अहं सर्वं जानामि इति। मूर्खजन, प्रतिनिविष्ट मूर्खजन इत्युक्ते किं? ये बलात् सन्ति, बलात् मूर्खजनाः सन्ति। तेषां चित्तम्, चित्तम् इत्युक्ते तेषां विचारधारा वा तेषां मनसि वा तेषां चित्तमेव आराधयेत्। आराधयेत् इत्युक्ते किं वदामः? न तु प्रतिनिविष्टजन मूर्खचित्तम् आराधयेत्। नाम ते कदापि प्रसन्नं न भविष्यन्ति। नाम यथा भवान् वदति, किमपि वदति चेत् ते न अङ्गीकुर्वन्ति। यत् किमपि वा वदतु ते न अङ्गीकुर्वन्ति। न तु मूर्खजनचित्त, न तु प्रतिनिविष्ट मूर्खजनचित्तम् आराधयेत्। आराधयेत्। शश अर्थ रैबिट। शश इत्युक्ते प्रतिनिविष्ट निविष्ट इत्युक्ते किं महोदय? प्रतिनिविष्ट इत्युक्ते हठात् इत्युक्ते यः स्वमतेन हठात् अस्ति। नाम किमपि श्रोतुं न इच्छति वा किमपि अन्यत् किमपि अन्यं विचारं न स्वीकरोति, कदापि न स्वीकरोति। प्रतिनिविष्ट मूर्ख। स्टबर्न वा महोदय? प्रतिनिविष्ट मूर्खजन चित्तम् आराधयेत्।
पर्यटन satisfied. आराधयेत् न तु प्रतिनिविष्टजनचित्तम् आराधयेत्। नाम satisfied इति वक्तुं शक्यते। पर्यटन इत्युक्ते किम्? पर्यटन अटति, अटन सर्वत्र अटति, पर्यटन भ्रमति, भ्रमति, भ्रमन्, अटति, पर्यटन। So Mahodaya, does this mean like this? So it may be possible to get oil from sand with effort, and it is it is possible to see the horn on a rabbit when you roam around. Whatever was the third one. So even it is possible to for an animal to drink water in a mirage, from a mirage, but it is not possible to satisfy a murka. प्रतिनिविष्ट मूर्ख जनचित्तम् तत् शक्यं नास्ति। वयं सर्वे जानीमः तत् सिक्तासु तैलं न प्राप्नुयात् खलु। अनन्तरं मृगतृष्णिकासु जलं न प्राप्नुयात्। अनन्तरं तृतीयं किमस्ति? शशक विषयाणमपि न आसादयेत्। तर्हि परञ्च एतत् सर्वं शक्यमस्ति, परञ्च प्रतिनिविष्ट मूर्खजनचित्तं न आसादयेत्। अस्य लयबद्धः अपि अस्ति। एतत् वयं सर्वे एकवारं पुनः सर्वं पठामः, नाम वदामः। अधुना अहं वदामि, भवन्तः कृपया वदन्तु, अनुवदन्तु। एक तस्य लयः अपि अस्ति। अस्तु, सरलमेव वदामः। लभेत् सिकतासु तैलमपि यत्नतः पीडयन्। लभेत् सिकतासु तैलमपि यत्नतः पीडयन्। पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः। पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः। कदाचिदपि पर्यटन् शशविषाणम् आसादयेत्। कदाचिदपि पर्यटन् शशविषाणम् आसादयेत्। न तु प्रतिनिविष्ट मूर्खजनचित्तम् आराधयेत्। न तु प्रतिनिविष्ट मूर्खजनचित्तम् आराधयेत्। एतदस्ति वस्तुतः नीतिशतके अस्ति। एतत् सुभाषितं नीतिशतके अस्ति। तत्र न तु प्रतिनिविष्ट मूर्खजनचित्तम् आसादयेत् इति स्वीकृत्य द्वित्राणि सुभाषितानि सन्ति। एतत् स्पष्टमस्ति वा? जया महोदय, लक्ष्मी महोदय, किं वक्तुमिच्छति सुभाषितकारः? प्रिया महोदय, किं वक्तुमिच्छति सुभाषितकारः? स्वशब्देन वदतु। दर्शयामि, एकनिमिषः। किं वक्तुमिच्छति सुभाषितकारः? अत्र सारांशः कः अस्ति इति वक्तुमिच्छति? त्रीणि उदाहरणानि अस्ति सुभाषिते। सिकतासु तैलं प्राप्तुं प्रायशः शक्यते। मृगतृष्णिकासु यत् पिपासा अस्ति स जलं प्राप्तुं प्रायशः शक्यते। शशि I'm searching for the word horn. विषाणं। शशि विषाणं प्राप्तुं शक्यते, परन्तु मूर्खस्य आराधनं न करोति। मूर्खस्य आराधनं मूर्खं न आराधयेत्। तस्य चित्तं न आराधयेत्। न तु प्रतिनिविष्ट मूर्खजनचित्तम् आराधयेत्। महोदय, थर्ड लाइन आसादयेत् इति। आसादयेत् प्राप्नुयात्।
प्राप्नुयात्। आसादयति। एतदपि स्वीकुर्मः। कस्य क्रमः अस्ति अधुना? मम क्रमः अस्ति महोदय। हाँ, पठतु। व्याघ्रीव। व्याघ्रीव तिष्ठति जरा परितर्जयन्ति रोगाश्च शत्रव इव प्रहरन्ति देहम्। आयुः परिस्रवति भिन्नघटादि भिन्नघटादिवा घटादिवाम्बः लोकस्तथाप्यहितमाचरितीति चित्रम्। अस्तु। सुख अनन्तरं कस्य क्रमः अस्ति? एकैकम् अधुना तस्य शब्दं पृथक् कुर्मः। कस्य क्रमः अस्ति? करोतु। मम अवसरः। व्याघ्रीव तिष्ठति जरा परितर्जयन्ति। अस्तु, व्याघ्री इव तिष्ठति। व्याघ्री इव तिष्ठति। इव तिष्ठति जरा। व्याघ्री इव जरा। एकनिमिषम्। जरा व्याघ्री इव परितर्जयन्ति तिष्ठति। जरा व्याघ्री इव परितर्जयन्ति। परितर्जयन्ति। तर्जयन्ति इत्युक्ते किम्? स्कोल्ड। परितर्जयन्ति। अतिशयेन तर्जयति। परितर्जयन्ति। परितर्जयन्ति तिष्ठति। परितर्जयन्ति इति पुनः शत्रुरूपम् अस्ति। तिष्ठति स्त्रीलिंगे। तिष्ठति। जरा व्याघ्री इव परितर्जयन्ति तिष्ठति। जरा इत्युक्ते किम्? वृद्धत्वं वा? जरा वृद्धत्वं। जरा कथा नाम कीदृशत्र? व्याघ्री इव परितर्जयन्ति तिष्ठति। तिष्ठति। जरा किं कार्यं कुर्वती अस्ति? नाम परितर्जयति तिष्ठति। जरा तिष्ठति। कीदृशी तिष्ठति? परितर्जयन्ति तिष्ठति। नाम आंग्लभाषायाम् उच्यते खलु, she is there, she is scolding and she is there at the same time. She is doing two things. She is scolding and she is there. Old age वा? अनिल महोदय, तत्र शत्रु प्रत्ययन्तम् अस्ति। परितर्जयन्ति दीर्घ इकारः। परितर्जयन्ति। माता भोजनं कुर्वन्ती अस्ति। कुर्वन्ती अस्ति। तत्र स्त्रीलिंगे शत्रु प्रत्ययान्तं रूपम् अस्ति। परितर्जयन्ति नाम एकस्मिन् एव काले क्रियाद्वयं भवति। तत्र एकस्मिन् एव काले क्रियाद्वयं भवति। शिक्षकः भ्रमणध्वनि पश्यन् पाठयति। नाम शिक्षकः पाठयति अपि, परञ्च वाट्सएप गणे यत् सन्देशमस्ति तत् पश्यति। शिक्षकः भ्रमणध्वनि पश्यन् पाठयति। यदा अहं शिक्षिका अस्मि तर्हि शिक्षिका भ्रमणध्वनि पश्यन्ति पाठयति। पश्यन्ति पाठयति। तथैव परितर्जयन्ति। तथैव परितर्जयन्ति। कुर्वन्ति, परितर्जयन्ति, पश्यन्ति, सर्वत्र तथैव। व्याघ्री इत्युक्ते टाइग्रेस। टाइग्रेस। व्याघ्री। व्याघ्री। व्याघ्रः व्याघ्री। सरस्वती महोदय, स्पष्टमस्ति वा? परितर्जयन्ति तिष्ठति। महोदय। यथा बालिका दूरदर्शनं पश्यति, पश्यन्ति, खादति। नाम खादन समकाले
सा दूरदर्शनमपि पश्यति। चालिका, यथा चालिका अस्ति, चालिका भ्रमणध्वनिं स्वीकुर्वन्ती चालयति, नाम एकस्मिन्नेव काले क्रियाद्वयं करोति, भ्रमणध्वनिमपि स्वीकरोति, वाहनस्य चालनमपि करोति। तथैव अस्ति, परितर्जयन्ती तिष्ठति। व्याघ्रीव जरा, का तिष्ठति? जरा तिष्ठति। जरा व्याघ्री इव परितर्जयन्ती तिष्ठति। अग्रे कस्य क्रमः अस्ति? पठतु, द्वितीयं पंक्तिं पठतु। जया महोदय। रोगाक्ष शत्रव इव प्रहरन्ति देहम्। रोगाश्च शत्रवः इव प्रहरन्ति देहम्। रोगाः च शत्रवः is like बहुवचनम, so शत्रवः इव प्रहरन्ति, हरन्ति प्रहरन्ति with उपसर्ग। तर्हि किं कः वद नाम किमस्ति आशयः? शत्रवः इवन् प्रहरन्ति। प्रहरन्ति। रोगा च शत्रव इव प्रहरन्ति देहं। देहं प्रहरन्ति। देहं प्रहरन्ति। देहं प्रहरन्ति। प्रहरन्ति। अत्र कर्ता कः अस्ति अस्मिन् वाक्ये? जया महोदय, कर्ता कः अस्ति? के प्रहरन्ति? रोगाः। रोगाः प्रहरन्ति। कं प्रहरन्ति? रोगाः कं प्रहरन्ति? देहं प्रहरन्ति। रोगाः देहं प्रहरन्ति। रोगाः नाम के इव प्रहरन्ति? कीदृशम्? जया महोदय, शत्रवः इव। शत्रवः, शत्रु तस्य बहुवचने किमस्ति? शत्रवः इव। अत्र पश्यतु, अत्र इव अस्ति खलु? इव इव इव। रोगाः प्रहरन्ति इत्युक्ते किम्? आघातं कुर्वन्ति। आघातं कुर्वन्ति, प्रहरन्ति। लक्ष्मी महोदय, रोगाः प्रहरन्ति। रोगाः कं प्रहरन्ति? देहं प्रहरन्ति। ताडयति वा महोदय? ताडयति न, नाम प्रहारं करोति। प्रहार अस्ति वा? प्रहार इति शब्दः। अटैक। अस्तु। अत्र शब्दः किमस्ति? रोगाः शत्रवः इव देहं प्रहरन्ति। अत्र इव अस्ति। इव इव इत्युक्ते किम्? अत्र रोगः रोगः देहं प्रहरति। प्रहरति is also fighting. हाँ, परञ्च अत्र तस्य आशयः अस्ति प्रहरन्ति नाम यथा शत्रु प्रहारं करोति खलु, नाम यथा पाकिस्तान प्रतिवेशी देशः अस्ति, सः प्रहरन्ति कुत्र? सीमायां तत्र प्रहरन्ति। तथैव अत्रापि तस्य आशयः अस्ति प्रहरन्ति। हाँ, अधुना पश्यतु, रोगः देहं प्रहरति। अत्र रोगाः न सन्ति, रोगः देहं प्रहरति।
तर्हि अत्र किं भविष्यति? शत्रु इव, शत्रुः इव, न तु शत्रवः। अत्र इव अस्ति खलु, यथा कर्ता अस्ति तथैव यस्य तुलना अस्ति इव, यस्मिन् कस्मिन् कस्यां विभक्तौ अस्ति? प्रथमा विभक्तौ अस्ति। एतदपि प्रथमा एकवचने एव भवेत्। अत्र रोगाः कस्यां विभक्तौ अस्ति? कर्ता अस्ति, प्रथमा विभक्तौ अस्ति, परञ्च बहुवचने अस्ति। अत्र अपि इव इत्युक्ते बहुवचने एव भवेत्, बहुवचने एव भवेत्। अवगच्छन्ति वा? अनिल महोदय, प्रिया महोदय। कर्तृपदस्य वचनमपि अनुसरति वा? येन सह तुलना अस्ति तस्य अनुगुणम् एव नाम एषः शब्दः भवति। रोगः शत्रु इव देहं प्रहरति, रोगाः शत्रवः इव च, रोगाः च शत्रवः इव देहं प्रहरन्ति। तो रोगः शत्रवः इव देहं प्रहरति इति न भवति, शत्रवः इव न भवति, शत्रुः इव भवति। शत्रु इव। अस्तु अस्तु। यथा अत्र भवति रोगस्य प्रभावः, रोगस्य प्रभावः रोगस्य प्रभावः भयंकरः अस्ति। रोगस्य प्रभावः शत्रोः रोगस्य प्रभावः शत्रोः प्रभावः इव भयंकरः अस्ति। अत्र रोगस्य प्रभावः शत्रोः, षष्ठी अस्ति, अत्रापि षष्ठी अपेक्षते। अवगच्छन्ति वा? आं महोदय। सरस्वती महोदय। सरस्वती महोदय स्पष्टमस्ति वा? इव इति शब्दस्य उपयोगः कंपेयरिंग द्वयोः परञ्च तत्र विभक्ति वचनं समानं भवेत्। रोगस्य प्रभावः शत्रूणां प्रभावः इव भयंकरः अस्ति इति न भवति। रोगस्य प्रभावः शत्रोः प्रभावः इव, रोगाणां प्रभावः शत्रूणां प्रभावः इव भवति। स्पष्टमस्ति वा यावत्पर्यन्तम्? रोगाः बहुवचनं, रोगाः बहुवचनं, शत्रवः अपि बहुवचनं भवेत्। बहुवचनं, प्रहरन्ति बहुवचनं। प्रहरन्ति तु भवेत् एव, तत्र तु अस्ति एव प्रहरन्ति, परञ्च अत्र शत्रवः इव प्रहरन्ति। अग्रे गच्छामः। आयुः परिस्रवति, कस्य क्रमः अस्ति वदतु? आयुः परिस्रवति, परिस्रवति, भिन्न घटादि वाम्बः, भिन्न घटादि घटात्, भिन्न घटात् अम्बः इव अम्बः। अम्बः इत्युक्ते जलम्, अम्बः इत्युक्ते जलम्। आयुः परिस्रवति भिन्नः घटात् इव
महोदय भिन्नघटात् अम्बः यथा भिन्नघटात् अम्बः स्रवति तथा I mean like Iva comes after भिन्नघटात् अम्बः इव आयुः परिस्रवति इव परिस्रवति आयुः परिस्रवति भिन्नघटात् इव अम्बः आयुः भिन्नघटात् अम्बः इव परिस्रवति आयुः भिन्नघटात् अम्बः भिन्नघटात् अम्बः इव परिस्रवति आयुः परिस्रवति अत्र शब्दद्वयं स्वीकुर्मः भिन्नात् घटात् अम्बः इव परिस्रवति वदतु राजश्री महोदय आयुः परिस्रवति आयुः परिस्रवति स्रवति इत्युक्ते किम् flowing it's reducing actually आयुः परिस्रवति घटात् जलं भिन्नघटात् जलं परिस्रवति तथा यथा भिन्नघटात् जलं परिस्रवति तथा आयुः अपि परिस्रवति भिन्नात् घटात् वा भिन्नघटात् भिन्नघटात् इत्युक्ते होल् तत्र ततः तत्र यत् भिन्नः अस्ति वा भग्नः अस्ति कुत्रचित् किञ्चित् तत्र जलं स्रवति घटात् जलं स्रवति आयुः अपि तथैव स्रवति परिस्रवति आयुः अपि परिस्रवति यथा जलं भिन्नात् भिन्नघटात् स्रवति तथैव आयुः अपि परिस्रवति आयुः अपि परिस्रवति एतत् स्वीकरोतु अन्तिमं लोकः कः पठति तथा अपि हितम् आचरति इति चित्रम् लोकः तथापि हितम् आचरति तथापि तथापि अहितम् आचरति इति अत्र सवर्ण दीर्घ संधि अस्ति आचरति इति चित्रम् लोकः तथापि अहितम् आचरति इति चित्रं दृश्यते स्पष्टमस्ति वा महोदय अधुना एकस्मिन् एव वाक्ये वदन्तु सर्वे प्रिया महोदय भवती करोतु इतः आरभ्य अत्र तथापि अस्ति तर्हि करोतु सॉरी हम किं करोमि एकस्मिन् एव वाक्ये सुभाषितं वदतु यद्यपि व्याघ्र यद्यपि जरा व्याघ्री इव परितर्जयन्ति तिष्ठति यद्यपि जरा व्याघ्री इव परितर्जयन्ति तिष्ठति रोगाः शत्रव इव देहं प्रहरन्ति तथापि रोगा च शत्रव इव देहं प्रहरन्ति यद्यपि आयुः भिन्नात् घटात्
यद्यपि अम्बः भिन्नात् घटात् परिस्रवति तथापि, परन्तु तत्र तथापि यद्यपि पश्यतु, यद्यपि जरा व्याघ्री इव परितर्जयन्ति तिष्ठति तथापि लोकः अहितम् आचरन्ति। यद्यपि रोगाः शत्रवः इव देहं प्रहरन्ति तथापि लोकः अहितम् आचरति। यद्यपि आयुः भिन्नात् घटात् अम्बः इव परिस्रवति तथापि लोकः अहितम् आचरति इति आशयः अस्ति। तर्हि अहितं न आचरणीयम्, अहितं न आचरणीयम् अस्माभिः। अवगच्छति वा प्रिया महोदय? श्रूयते वा अधुना? प्रिया महोदय अवगच्छति वा? आम् महोदय, अत्र किमर्थं चित्रम् आगच्छति? इति चित्रम् इति दृश्यते समाजे, इति चित्रं दृश्यते अधुना समाजे, तादृशं चित्रम् अधुना दृश्यते। विचित्रं महोदय, चित्रं मीन्स विचित्रम्. I mean, like all these things happen, still lokah anyasya ahitam acharati. Swasya, I mean, like swasya nothing shashwatam. Swasya jara iva chati rogaha cha shatrava iva praharanti ayuhu ayu परिस्रवति still तथापि लोकः अन्येषां अहितम् आचरति इति चित्रम् इति चित्रम् अस्ति, इति चित्रम् अधुना वर्तते, इति चित्रम् अधुना समाजे वर्तते, विद्यते इति तस्य अर्थः। अहितम् आचरति इत्युक्ते अहितम् आचरति। महोदय, फर्स्ट लाइन जरा व्याघ्री इव परितर्जयन्ति तिष्ठति, तस्य अर्थं किं भवति? जरा इत्युक्ते किं? वृद्धत्वं। जरा तिष्ठति, परंच जरा तिष्ठति केवलं तिष्ठति न, परितर्जयन्ति। यदा तिष्ठति तदा परितर्जयन्ति। She is staring you in the face. The old age is staring you in the face. She is standing there and staring you in the face. परितर्जयन्ति, तिष्ठति. Scares. Yeah, it is there. It scares. Yeah. कीदृशी व्याघ्री इव, व्याघ्री किं करोति? व्याघ्री गर्जति, तथैव। So what is scolding? You said scolding, right? परितर्जयन्ति, तर्जयन्ति scolding, परितर्जयन्ति। परि इत्युक्ते किंचित अतिशय भाव तत्र दर्शयति, अतिशयेन। परिपृच्छति, परितर्जयति, परिस्रवति अपि अस्ति खलु, परिस्रवति। शीलनं करोति, परिशीलयति, किंचित तत्र किं वदामः, अतिशय नाम भाव किंचित अधिकम् अस्ति। परिपृच्छति, परितर्जयति, परितिष्ठति, तथैव अस्ति। उपसर्ग अस्ति परि इति। स्पष्टमस्ति वा? अग्रे गच्छामः वा? Mahodaya, so he is giving 3 examples to show how people are still wasting their time. Exactly. How people are still doing ahitam.
in spite of these three things staring you in your face, people are still involved, or people are still doing ahitam towards others, or non-cooperating or being selfish or whatever. In spite of these three very tangible things, that they're staring you in your face. It's there. It's very much there. We can see that, but still we are ignoring and we are being unfair to others. एकम इतोपि एकम स्वीकुर्मः। एकनिमेषः। अत्र लिखितं नास्ति, अहम् अधुना एव लिखामि। गुणायन्ते, एकनिमेषः। गुणायन्ते दोषाः सुजनवदने दुर्जनमुखे गुणाः दोषायन्ते विस्मयपदम्। तावत्पर्यन्तं वेदं स्वीकुर्मः। हाँ, कः वदति अधुना? करोतु। कस्य क्रमः अस्ति? मधुमती महोदय, भवती स्वीकरोतु। गुणायन्ते दोषाः सुजनवदेन दुर्जनमुखे। गुणाः दोषायन्ते तत् इदमपि विस्मयपदं। महामेघः क्षारं पिबति कुरुते वारि मधुरम्। गुणायन्ते दोषाः सुजनवदने दुर्जनमुखे। गुणायन्ते दोषाः सुजनवदने। गुणायन्ते दोषाः गुणादोषाः। अत्र क्रियापदं किमस्ति राजश्री महोदय प्रथमे वाक्ये? राजश्री महोदय। सुजन वदने न मुखे अस्ति maybe we have to add अस्ति। अत्र करोतु। गुणायन्ते सुजनवदने। अत्र एतादृशं कुर्मः। दोषाः गुणायन्ते सुजनवदने दोषाः गुणायन्ते। गुणायन्ते इत्युक्ते गुणे परिवर्तनं भवति भवन्ति। गुणे दोषाः गुणायन्ते। दोषाः गुणायन्ते कदा कुत्र? सुजनवदने। सुजनवदने इत्युक्ते यः सुजनः अस्ति, सज्जनः अस्ति, सुजनवदने। सुजनवदनम् इत्युक्ते किम्? सुजनस्य वदनं।
सुजनस्य वदनं यदा दोषपूर्णः अस्ति तर्हि सः दोषः गुणा इव परिवर्तयन्ते। दोषाः सुजनवदने गुणायन्ते। अवगच्छन्ति वा यावत्पर्यन्तम्? दोषाः सुजनवदने गुणायन्ते। जनस्य मुखात् दोषाः गुणान् इव वा गुणान् परिवर्तयन्ते। अनिल महोदय। गुणान् परिवर्तन्ते इत्युक्ते गुणायन्ते नाम तेषां दोषानां परिवर्तनं गुणान् मध्ये भवति। यद्यपि दोषः करोति तथापि सः गुणः इव स्वीकुर्वन्ति जनाः। यदा सज्जनः अस्ति, कश्चन सज्जनः अस्ति, सः दोषः करोति, परञ्च तस्य दोषस्य गुणे परिवर्तनं भवति। किमर्थं परिवर्तनं भवति? सः सज्जनः अस्ति अतः। सः सज्जनः अस्ति अतः तस्य दोषवचनं गुणवचनम् इव भवति। स्वप्ना महोदय। गुणायन्ते। So, if I can say it in English, a good person's, even a false statement said by a good person is considered to be the truth. Yes. Yes, that is how it is. Exactly. दोषाः गुणायन्ते सज्जनवदने इति प्रथमम् अस्ति। दोषाः सुजनवदने गुणायन्ते। अनन्तरं किं भवति? गुणाः दोषायन्ते। गुणाः दोषायन्ते। गुणाः कुत्र दोषायन्ते? दुर्जनमुखे। दुर्जनमुखे गुणाः दोषायन्ते। नाम यः दुर्जनः अस्ति, यः सज्जनः नास्ति, यस्य प्रतिमा दुर्जनः इति अस्ति, सः यदा गुणवचनम् अपि वदति चेत् दोषायन्ते। गुणवचनम् अपि दोषायन्ते। कार्तिक महोदय अवगच्छति वा? आम् महोदय। तर्हि अत्र वाक्यद्वयं भवति। गुणायन्ते दोषाः सुजनवदने, दुर्जनमुखे गुणाः दोषायन्ते। तर्हि अग्रे किं वदति सुभाषितकारः? तत् इदम् अपि विस्मयपदम्। तद् इदमपि विस्मयपदम्। तद् इदमपि न विस्मयपदम् इति अस्ति। क्षम्यताम्, अहं दोषं कृतवान्। नो अस्ति अत्र। तद् इदमपि नो विस्मयपदम्। तम् इदमपि न विस्मयपदम्। तम् इदमपि न विस्मय। नो इत्युक्ते किं महोदय? अत्र किम् अस्ति? अत्र नः अस्ति खलु? नः भविष्यति। नः नो वा? भविष्यति। हाँ, नो इस् इक्वल टु नः। अत्र सन्धिकार्ये तत्र नो भविष्यति। नो भवति। अस्तु। तत् इदमपि न विस्मयपदम्। अस्मान् विस्मयपदं न दृश्यते इति भावः इति मन्ये। विस्मयपदम् इत्युक्ते किं? तत्र किमपि आश्चर्यं नास्ति। विस्मयपदम् इत्युक्ते आश्चर्यं नास्ति, न विस्मयपदम्। दोषाः सुजनवदने गुणायन्ते, गुणाः दुर्जनमुखे दोषायन्ते। इदं सर्वं विस्मयपदं नास्ति, इदं सर्वं आश्चर्यकारकं नास्ति। अग्रे किं वदति? महामेघः क्षारं पिबति,
कुरुते वारे मधुरम। महामेघः इत्युक्ते किं? मेघः इत्युक्ते किं? मेघः क्लाउड। हाँ, महामेघः इत्युक्ते बृहत् नाम बृहान् मेघः। महामेघः क्षारं पिबति। किं पिबति महामेघं? क्षारं पिबति। महामेघं क्षारं कुतः पिबति? समुद्रात्। महामेघः किं करोति? जलं स्वीकरोति। कुतः स्वीकरोति? समुद्रात् स्वीकरोति। कीदृशं जलम् अस्ति समुद्रे? क्षारं जलम् अस्ति। क्षारं जलम्। तर्हि महामेघः क्षारं पिबति। महामेघः क्षारं पिबति। कुरुते वारी मधुरम। वारी इत्युक्ते जलं। वारी इत्युक्ते जलं, वर्षा। क्षारं जलस्य परिवर्तनं कथं करोति? मधुरं जले करोति। कुरुते, क्रू धातु अस्ति, उभयपदी अस्ति, करोति कुरुते। अत्र एकः अस्ति, यत्र उभयपदी अस्ति अत्र कुरुते इत्युक्ते स्वयं करोति, अतः कुरुते। स्वयं करोति अतः कुरुते, अतः आत्मनेपदी अस्ति। हाँ, तर्हि महामेघः किं करोति? महामेघः क्षारं पिबति। महामेघः मधुरं वारी कुरुते। मधुरं वारी कुरुते। अत्र मधुरं किमर्थम् अस्ति? मधुरः किमर्थं नास्ति? वारी नपुंसकलिङ्गम्। उत्तमं, वारी नपुंसकलिङ्गे अस्ति, अतः मधुरं। विशेषण विशेष्य भाव अस्ति अत्र। वारी मधुरं वारी, वारी वारिणी वारिणी। महामेघः मधुरं वारी कुरुते। स्पष्टमस्ति वा? जया महोदय स्पष्टमस्ति? प्रिया महोदय? क्षारम् इत्युक्ते ओशन वाटर वा साल्ट वाटर? साल्ट वाटर। क्षार इत्युक्ते साल्ट। तर्हि महामेघः किं करोति? क्षारं जलं पिबति, तस्य परिवर्तनं मधुरं जले, मधुरजले करोति। क्षारम् इत्युक्ते एसिड् अपि वा महोदय? आम्लम् इत्युक्ते एसिड्। अस्तु। साल्ट सावर् खलु? आम्ल इत्युक्ते सावर्। हाँ, that is true. Gooseberries also आम्ल। परञ्च आम्ल इत्युक्ते एसिड् अपि अस्ति। नाम रसायन क्षेत्रे वदामः खलु आम्ल। अमिलम् अर्थद्वयम् अस्ति खलु। अमिलं किम्? लवणजलं। क्षारं लवणजलम् अपि अस्ति। क्षारं लवणजलम्। आम्ल acid भविष्यति महोदय। Acids itself that salt taste. ततः प्राप्नोति महोदय। प्रथम लाइन दुर्जनमुखे उपयोगं। दुर्जनमुखे तत्र अस्ति, परञ्च अर्थः प्रथम नाम त्रयाणां पदानाम् अर्थः अस्ति। सेकंड लाइन इट रेफर्स टू सेकंड लाइन। अत्र पश्यन्तु। ओके। प्रथमपङ्क्तौ एतदेव स्वीकरोतु। गुणायन्ते दोषाः सुजनवदने। अनन्तरं सः किं वदति? गुणाः दोषन्ते। अस्तु। दुर्जनमुखे गुणाः दोषायन्ते तद् इदमपि नो विस्मयपदम्। अन्तिमं किमस्ति? अन्तिमं पङ्क्तिः। फणी क्षीरं पीत्वा वमति गरलं तु दुःसह। सर्पः क्षीरं पीत्वा
दुस्सहतरम. दुस्सहतरम. Unable to bear. Not bearable. दुस्सहतरम. दुस्सहतरम गरलम वमति. दुस्सहतरम गरलम वमति. Garalam is poison. गरलम इत्युक्ते विषम. दुस्सहतरम. दुस्सहतरम इत्युक्ते सह न दुस्सहतरम सहनं न कर्तुं शक्नुमः. असहनीयम. दुस्सहतरम गरलम इत्युक्ते विषम. वमति कः फणि. फणि फणि इत्युक्ते सर्पः. परञ्च सर्पः किं करोति? क्षीरं पिबति. सम्यक् सम्यक् किमपि स्वीकरोति, परञ्च यद् ददाति तत् सम्यक् नास्ति इति तस्य अर्थः. महामेघः किं करोति? क्षारं स्वीकरोति, परञ्च मधुरं ददाति. क्षारं स्वीकरोति, मधुरं ददाति, परञ्च सर्पः किं करोति? क्षीरं स्वीकरोति, किञ्चित् दुस्सहितं तत्र दुस्सहितं वमलं गरलं वमति. तावदेव सज्जनाः दोषां स्वीकृत्य गुणभाषां वदन्ति इति तस्य अर्थः अस्ति, आशयः अस्ति, ये सज्जनाः सन्ति तेषु मुखे दोषाः अपि गुणाः भवन्ति. ये दुर्जनाः सन्ति तेषां मुखे गुणाः अपि दोषाः भवन्ति. किमर्थं? यथा अत्र उदाहरणमस्ति. महामेघः क्षारं पिबति. महामेघः इत्युक्ते सुजन नाम सज्जनः इति स्वीकरोतु. फणि इत्युक्ते दुर्जनः. एतादृशम् अस्ति. परिवर्तनं भविष्यति. गरलम् इस् विषम्. गरलम् इस् विषम्. महोदय, अत्र यद्भावं तद्भवति. सम्यक् वा? किं? यद्भावं तद्भवति. भावं न, वस्तुतः भावस्य विपरीतं भवति खलु. यत् वर्तनं तथा भवति. यत् आचरणं यथा कार्यं करोति तथा भवति. I mean to say, even if सज्जनाः दोषाः कुर्वन्ति चेत् ते गुणाः इव सर्वे स्वीकुर्वन्ति खलु. किमर्थं? I mean, like सज्जनस्य intention is good, right? So no, exactly. It is not like that. I think this is how it is. If you compare, just like how the clouds take salty water and give us the fresh sweet water, same way the good people take all the, even though it is faulty things, they make it as a good thing. They find good things even in the dosham. But whereas the durjana, even in the good things, they are finding fault. Just like how the snake is drinking milk and then it is just throwing visham. Rather than finding, it should be converting. Converting, yeah. Parivartanam karoti. Parivartanam karoti. Yeah. It is not because somebody else is not thinking that for good people, they are not thinking that, oh, even they make bad, they are not considered as good. They convert the bad things to good things. They're capable of converting the bad things to good. Astu. Dosha गुणायन्तो सुजनः. इत्युक्ते सज्जनः यदा वदति दोषः करोति तथा नास्ति. सज्जन दोषं स्वीकृत्य तस्य गुणे परिवर्तनं करोति इति अस्ति वा? अस्तु. ये अन्ये दोषाः कुर्वन्ति तं स्वीकृत्य वा तान् स्वीकृत्य तस्य गुणे परिवर्तनं करोति इति भावः अस्ति वा? कार्तिक महोदय? न महोदय, अहं चिन्तयामि
Transforming, maybe transforming, parivartanam, transforming. Convert or transform. Portray even the bad as the good. Good people. Portray. I mean, like सज्जनस्य दोषाः अपि गुणाः इव दृश्यन्ते. I mean, like from other persons. I mean, like if Sajjanaha do some doshaha, the other people think it as good because of what kind of person he is. So they cannot consider it as a dosha. No, Mahodaya, you have to consider the simile here. They are comparing good people to clouds, Meghaha, and Durjana to snake or funny. प्रिया महोदय भवत्याः किं मतमस्ति? अहं चिन्तयामि सरस्वती महोदय भगिनी यत् वदति तत् सत्यं. Because you cannot give free pass to good people just because they are good people. They have ability to convert a virtue, a vice into a virtue, and a virtue into a vice. Probably superficially it means that whatever comes out of their mouth is good, but just because it's a bad person, that does not mean whatever comes out of their mouth is bad. It means their ability to perceive things, they make a vice out of even a virtue, whereas a Sajjanaha will make a virtue out of a vice. Example is a guru. Guru or a teacher will make a bad student to the good student. Same way. Okay. Anil Mahodaya. No, in Tamil you have Anil Mahodaya Mudita. In Tamil you have a very similar example. Where they say you serve dirty water or you serve salty water, whatever, to a nariyal, tree. It still gives you, and what you give it, you throw it at its legs. It gives it back through its, from its head. With all humility, it gives you sweet water. So there's a very similar saying. It converts. So I also think. My thinking was not like that. But yes, I think this is a more apt meaning, very close to that. So I think this is correct. So maybe they take in the vice and give out the virtue, and whereas the other side takes in the virtue and gives out the vice. This is how it is. Yeah, they even compare cow also, like that. It eats just grass, but it gives nice milk. Like Lord Shiva taking the Visham and then doing good for them. अस्तु तर्हि इतोपि एकम् अस्ति. अस्तु तर्हि अस्माकं परीक्षायां तु एतत् सर्वं भविष्यति. यथा एकं सुभाषितम् अस्ति, तस्य विवरणं ददातु वा तस्य किमपि 10 वा 15 वाक्यानि लिखतु स्वशब्देन, अर्थः संस्कृतेन वा आङ्ग्लभाषायाम् इति अहं न जानामि, परञ्च तस्य अर्थलेखनम् अस्ति. आङ्ग्लभाषायाम् अस्ति चेत् सरलमेव भवति, परन्तु संस्कृतेन अस्ति चेत् किञ्चित् काठिन्यं प्रायशः वर्तते. अधुना 10 निमेषाः अवशिष्टाः. किं कुर्मः? किमपि सम्भाषणस्य अभ्यासं कुर्मः. Mahodaya, एकः प्रश्नः अस्ति about Visheshanam and Visheshyam. When there are two things, for example, my sister's friend, the wedding is in my sister's friend's house. When you had like a friend's big house like that, how should that be? See, when the second one will be Saptami Vibhakti, first is Sashti Vibhakti. How to say that in Sanskrit? Like, should we convert everywhere the same? When there are two. So, vadatu, kim asti vakyam? The wedding is in my best friend's sister's big house.
विवाह मम प्रियः मित्र प्रियं मित्रं बेस्ट फ्रेंड्स सख्या सख्याः विवाह मम अनुजाया सख्या sisters sister mama अनुजायाः सख्यायाः गृहे बृहत् गृहे विशाले गृहे ओके विशालं गृहं विशाले गृहे भवति अधुना अत्र यदा सखी विशाला अस्ति गृहं विशालम् अस्ति खलु यदा सख्या अनुजायाः विशालायाः सख्यायाः गृहे अस्ति विशेषणं कुत्र अस्ति तस्य विशेष्य कुत्र अस्ति तदनुगुणम् अत्र विशेषणं भवति विशालायाः सख्यायाः गृहे भवति अत्र सखी विशाला अस्ति सरस्वती महोदय सखी विशाला तु नास्ति गृहं विशालम् अस्ति विशाले गृहे अस्ति अवगच्छति वा यदा विवाह विशालः अस्ति तर्हि किं भवति विशालः विवाह मम अनुजायाः सख्याः गृहे भवति she said अनुजायाः best friend so sakhya priyaah sakhyaah no प्रिया सख्यायाः गृहे भवति Yeah, so here we don't have to convert the priya to. It is optional. It is your choice. You can say no need for. We can do that. This is also okay, but this is also okay. Priya sakhyayaha gruhe bhavati. Mhoday, atra priya क्षम्यतां प्रिय सख्यायाः प्रिय अत्र प्रातिपदिकं प्रिय अस्ति प्रिय सख्यायाः गृहे भवति अस्तु स्पष्टमस्ति वा सरस्वती महोदय Yeah, but if we actually Sakhi is Pullinga Strilinga. Nadi. Then Priya only, right? Priya, correct? Priya is... तत्र समासः अस्ति खलु अतः प्रिय सख्यायाः. If we separate, then it becomes. If we priyayaha sakhyayaha. But then there is a confusion. The priyayaha goes with anujaha or sakhya. So it depends on when you say it. Anujayaha, priyayaha, sakhyayaha, gruhe bhavati. Yeah. If you say priyayaha, anujayaha, sakhyayaha, then... Visheshanam is always preceded by Vishesham. Khalu Mahoday? Mahoday, Priya Pratipadikam khalu? Priya Pratipadikam. Priya Pumlinge Priya Pratipadikam. Strilinge Priya Pratipadikam khalu? I mean, like, if you make a single word, the Pratipadikam Priya itself goes with the Sakhi. If you are doing like one full word, Priya Sakhi is Priya Sakhi, not Priya Sakhi. Rama Shabde Rama eva Pratipadikam khalu? Tadrisham Priya api Pratipadikam. पश्यतु अत्र यथा सुन्दरः प्रातिपदिकम् अस्ति खलु सुन्दरः सुन्दरी सुन्दरम् अत्र प्रातिपदिकं किम् अस्ति सुन्दर प्रातिपदिकं सुन्दर सुन्दरी सुन्दर अत्र प्रातिपदिकं सुन्दर अस्ति तस्य स्त्रीलिंगे रूपं सुन्दरी इति अस्ति. Yeah, similarly Priya is Pratipadikam
भवत् इति प्रातिपदिकमस्ति, पुल्लिङ्गे तस्य रूपमस्ति भवान्। अत्र प्रातिपदिकं तु भवत् अस्ति खलु, अतः अत्र प्रिय एव आगच्छति। प्रिय सखी। अस्तु महोदय, धन्यवादः। Mahodaya, you just said that Anil Mahodaya had said if you separate the word Priya, then you will not know if it goes with Anujaya or Sakhya. So it depends. If you put Priyayaha, Sakhyayaha, then it becomes the Visheshanam of Sakhyayaha. But then isn't it true that in Sanskritam, it doesn't matter where you interchange the words, the meaning should be the same? But that is only for Kavya. That is not for Lokavya. Yeah. That is for Kavya. The Kavyakar has the permission to put anything anywhere. Kavyakar. The poet can do anything with that. But in our Vyavahar, we have to put it exactly. So if I say Priyayaha, Anujayaha, Sakhyayaha, then the Priya goes with Anuja, not with Sakhya. So my dear sister, it will become. Yeah, my dear sister's friend. What I understand, even in conversation we can do, but the point is, if it is creating confusion, then you have to maintain the order. Yeah. No, the Visheshanam is always preceded by Vishesham. Not necessary. Not necessary. Because I never see. I mean, like Grihe, Vishale. No, Anilji, it will always have to be preceded by Visheshanam. Vishesham is always preceded by Visheshanam. Take a simple example. Balakaha patham pathati. Balakaha bruhantam patham pathati. Bruhantam bruhantam. Balakaha bruhantam patham pathati. Chaturah balakaha bruhantam patham pathati. Now here you can put anything. Balakaha chaturah bruhantam balakaha chaturah patham pathati. Even then dvitiya asti ataha bruhantam patham iti, that we can understand. But if there are two words, then it will have to go with this. You will have to say chaturah balakaha bruhantam patham pathati. Asundaram patham pathati. Yeah. Tathaiva bhavati. So if you have two words and two Visheshanam, then you will have to put it there. Acharya Mahoday, tatra dvisandarbhe iti bhavati iti manye. Yada vayam dvikarmaka dhatva svikrutva dvikarmaka prayogam kurvanti chet, tatra order is very important. Adhuna api atra षष्ठी विभक्ति यत्र भविष्यति संबंध सर्वदा विशेषण विशेष्य should always that rule should be followed. काव्यम अपि इति भवति इति मन्ये. काव्ये भवति, तत्र नियम तु सर्वत्र अस्ति एव, विशेषण विशेष्य भावस्य, परञ्च तत्र स्थापनं काव्ये कुत्रापि भवितुम् अर्हति. तत्र गुणायन्ते दोषाः दुर्जने, गुणायन्ते दोषाः सुवचने, अनन्तरं किमस्ति, दुर्जने अस्ति खलु. तत्तु एकस्मिन् एव पङ्क्तौ न भवति, कुत्रापि भवितुम् अर्हति. परन्तु यदि सः कोऽपि षष्ठी विभक्ति प्रयोगं करिष्यति चेत् तत्र to make it very specific, there also the काव्यम् अपि विशेषण विशेष भाव भवति इति चिन्तयामि. काव्ये वा? आम् आम्. काव्ये तथा न दृश्यते. काव्ये तु तत्र अनुमति अस्ति कुत्रापि स्थापयितुं. चतुरस्य बालकस्य गृहम् अत्र अस्ति, चतुरस्य बालकस्य संस्कृत पठनं प्रचलति, तत्र तु भवति एव. बालकस्य संस्कृत पठनं चतुरस्य भवति इति तु लोके सम्यक् न दृश्यते खलु. अतएव महोदय, इदानीं समयः जातः, परन्तु अग्रिमकक्षायां can you please do पुनस्मरणम् of Shatra? I did not understand what you taught. Shatru we have not learned. Shatru Shanach. We didn't. No, we have not learned yet. Okay. Yeah. Shatru Shanach tu न भवति. Shatru Shanach प्रत्ययौ तु शिक्षा पाठ्यक्रमे स्तः. शिक्षा पाठ्यक्रमे अस्मिन् पाठ्यक्रमे परञ्च सरलमेव अस्ति.
Shatrushana. Mahodaya, I mean like my senior told they will ask in Parichaya also, Mahodaya. Shatrushanach. Astu patama. Chinta nasti patama. Saralam asti chinta nasti patayama. Mahodaya, अग्रिम लता कक्षा कदा आरम्भं भवति? किमर्थं भवती पुनः एकवारं पञ्जीयनं कर्तुम् इच्छति वा? मम सख्याः सखी पृच्छति। प्रायशः अग्रिमे वर्षे एव न वा नवेम्बर् डिसेम्बर् मासे प्रायशः भविष्यति। अस्माकं पाठ्यक्रमस्य समाप्तेः अनन्तरं भविष्यति। I think I need to take this class again. Oh, really? Just for me to understand it better. एवं वा? पुस्तकं नास्ति वा भवत्याः समीपे? अस्ति महोदय। अस्ति वा? ओ। I don't have Mahodaya. I'm yet to do the Pravesha. I will do in July, August. Oh, evam va? Yeah. Mahodaya, even after Parichaya, I would like to join your class, Mahodaya. It helps a lot in Sambhashana, Mahodaya. I learn more. सम्भाषणार्थं वा? अस्तु अस्तु स्वागतमस्ति। राजश्री महोदय प्रवेश यावत् पर्यन्तं न उत्तीर्णा वा भवती? July. Even I haven't given G. अस्तु चिन्ता नास्ति। स्तर तु अस्ति भवत् नाम सर्वेषां स्तरं तु नाम उत्तममेव चिन्ता नास्ति परञ्च एकवारं परीक्षां लिखतु। कदा लेखिष्यति प्रिया महोदय भवती? राजश्री महोदय भवती कदा लेखिष्यति? जुलै न ऑगस्ट मासे वा? भवती अपि ऑगस्ट मासे वा? August, they told me July. I would like August. So I think different Sanskrit Bharati have different. Mine is from Bangalore, so I think they said August most probably. So I am taking through Arsha Seva Kendra only. They said July. July for Pravesha. Pravesha. You are also taking Pravesh, Karthik Mohoday? Mohoday. I am attending Satyam class also. Oh, you are also attending Satyam. Okay. तरी सरस्वती महोदय सम्यक् पठतु पुनः एकवारं मा करोतु लता कक्षा अग्रिमे वर्षे नाम किं शिक्षा नाम मालती इति कक्षां स्वीकरोतु सरलाः विषयाः विशेषण विशेष अत्र अस्ति वा काठिन्यम् अस्ति वा कुत्रापि कर्मणि प्रयोगे अस्ति वा काठिन्यम् अस्ति वा कुत्रापि No, only thing is I'm not practicing enough. Same here, Mahodaya. I'm not practicing, so I forget. एवं वा तत्तु अभ्यासस्य आवश्यकता तु अस्ति एव पुस्तकं परिचय पुस्तकं परीक्षानन्तरमेव लभ्यते वा If you clear Pravesha they will give महोदय परञ्च अस्माकं जालपुटे नाम ड्रैव् मध्ये परिचय पुस्तकस्य PDF रूपान्तरं कृतं तत्र स्थापयन् अस्ति ड्रैव् मध्ये अस्ति ततः स्वीकरोतु पुस्तकम् अस्तु अनन्तरम् अभ्यासं करोतु भवती अपि करोतु राजश्री महोदय भवती अपि करोतु कृपया अस्तु समापयामः अस्ति वा अन्य कोऽपि प्रश्नः लक्ष्मी महोदय वा जया महोदय शान्तिमन्त्रेण समापयामः प्रिया महोदय भवती दास्यति वा शान्तिमन्त्रम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् लोकाः समस्ताः सुखिनो भवन्तु ओम शान्ति शान्ति शान्तिः अस्तु मिलामः धन्यवादः सर्वेभ्यः धन्यवादः महोदय धन्यवादः महोदय धन्यवादः धन्यवादः महोदय। धन्यवादः महोदय।